समाधिभक्ति। स्वात्माभिमुखसंवित्तिलक्षणं श्रुतचक्षुषा पश्यन् पश्यामि देव त्वां केवलज्ञानचक्षुषा। शास्त्राभ्यासो जिनपतिनुतिः सङ्गतिः सर्वदार्यैः सद्वृत्तानां गुणगणकथा दोषवादे च मौनं सर्वस्यापि प्रियहितवचो भावना चात्मतत्त्वे सम्पद्यन्तां मम भवभवे यावदेते पवर्गः। जैनमार्गरुचिरन्यमार्गनिर्वेगता जिनगुणोस्तौ मतिः निष्कलङ्कविमलोक्तिभावनाः सम्भवन्तु मम जन्मजन्मनि। गुरुमूले यति निचिते चैत्यसिद्धान्तवार्धिसद्घोषे मम भवतु जन्म जन्मनि सन्न्यसंसमन्वितं मरणं। जन्म जन्म कृतं पापं जन्मकोटिमुपार्जितं जन्म मृत्युजरामूलं हन्यते जिनदर्शनात्। आबाल्याज्जिनदेव देव भवतः श्रीपादयोः सेवया सेवासक्तविनयकल्पलतया कालोद्ययावद्गतः। त्वां तस्याः फलमर्थे तदधुना प्राणप्रयाणक्षणे त्वन्नाम प्रतिबद्धवर्णपठने कण्ठोऽस्वकुण्ठो मम। तव पादौ मम हृदये मम हृदयं तव पदद्वये लीनं तिष्ठतु जिनेन्द्र तावद्यावन्निर्वाणसम्प्राप्तिः। एकापि समर्थेयं जिनभक्तिर्दुर्गतिं निवारयितुं पुण्यानि च पूरयितुं दातुं मुक्तिश्रियं कृतिनः। पञ्चरिञ्जयणामे पञ्चयमधिसायरे जिणे वन्दे पञ्चजसोयरणामि पञ्चे सीमन्दरे वन्दे रैणतयं च वन्दे चौवीसजिने च सर्वदा वन्दे पञ्चगुरूणां वन्दे चारणचरणं सदा वन्दे। अर्हमित्यक्षरं ब्रह्मवाचकं परमेष्ठिन सिद्धचक्रस्य सद्बीजं सर्वतः प्रणिदध्महे। कर्माष्टकविनिर्मुक्तं मोक्षलक्ष्मीनिकेतनं सम्यक्त्वादिगुणोपेतं सिद्धचक्रं नमाम्यहम्। आकृष्टिं सुरसम्पदां विदधते मुक्तिश्रेयो वश्यतामुच्चाटं विपदां चतुर्गतिभुवां विद्वेषमात्मैनसाम्। स्तम्भं दुर्गमनं प्रति प्रयततो मोहस्य सम्मोहनं पायात् पञ्चनमस्क्रियाक्षरमयी साराधना देवता। अनन्तानन्तसंसार सन्ततिच्छेदकारणं जिनराजपदाम्बुजस्मरणं शरणं मम। अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष जिनेश्वर। नहि त्राता नहि त्राता नहि त्राता जगत्त्रये वीतरागात् परो देवो न भूतो न भविष्यति। जिने भक्तिर्जिने भक्तिर्जिने भक्तिर्दिने दिने सदा मेस्तु सदा मेस्तु सदा मेस्तु भवे भवे। याचें याचें जिन तव चरणारविन्दयोर्भक्तिं याचें याचें पुनरपि तामेव तामेव। विघ्नौघाप्लयं यान्ति शाकिनीभूतपन्नगः विषं निर्विशतां याति स्तूयमाने जिनेश्वरे। अक्षरपयत्तहीनं मत्ताहीनं च जम्मये भणियं तं खमौनाणदेवय मज्जविदुःखक्षयं दिन्तु। इच्छामि वन्ते समायवती गावसुकोतस्सालोचं रणत्य सर्वपरमपज्झाणलक्षणं समायवते नित्यकालं अंचेमि पूजेमि वन्दामि नमंसामि दुःखखौ कमखौ बोहिलाओ सुगैगमनं समायमरणं जिनगुणसम्पत्ति होमज्जम्।